मर्कस्य ते उत्तमादानमपि वेदाहमेदं पुरुषं महान्तमादित्यवर्मणः तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन्नातस्तुर्भुवनानि विश्वा जो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मणे रुचं ब्रह्मं जनयन्तो देवा अग्रे तद्ब्रुवन् जत्वैवं ब्राह्मणो विद्यात् च देवा असन्वशे श्रेष्ठते लक्ष्मीश्च पत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्याप्तं ईश्वरन्निकानां इकानां सर्वलोकं इकानां हरे ॐ हरि ॐ आशोषिषाणो व्यकभो न भीमो घना घना शोभनश्चर्वणीनां संक्रन्दनो निमिक एकवीरः शतगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेन निमितेन जिष्णुना जप्तारेण दुश्चवनेन दुष्णुना तदिन्द्रेण जयतत्सहध्वं जुधो नर इकोस्तेन भीष्णा स इकोहस्तैः सनिकङ्गभिर्वशी सगुंसष्टासयुध इन्द्रो गणेन सगुंसष्टजितोमपावाहो सद्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारथेन रक्षो वामित्रान् अपबाधमानः प्रभञ्जत्सेनाः प्रमिनो जुधाजयन्नस्माकमेद्यवितारतानां बलविद्यायस्ताविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्त्वासहोजा जैत्वमिन्द्ररथमातिष्ठगोवित गोत्रभेदं गोविदं वज्रबाहुं जयन्तमज्मप्रमृणन्तमोजसा हिमगुं सजाता अनुवीरयध्वमिन्द्रगुंसकायो अनुसगुंरमध्वम् अभिगोत्राणि सहसा गामानोदयोवीरः शतमन्युरिन्द्रः दुश्चवनः पृतनाकाडयुद्धोऽस्माकगुंसेना अवतु प्रयुसो इन्द्र आसन्नेता बृहस्पतिर्दक्षिणा जुभ्यः पुर एतु सोमः देवसेनानामभिभञ्जतेनां जयन्तीनां मरुतो जपद्ब्रह्म इन्द्रस्य प्रणष्टो वरुणस्य राज्ञ आदित्यानां मरुतागुं